हरि ओम श्री गुरुभ्यो नमः। हरि ओम इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये बालकांडे अष्टाविंशः सर्गः। प्रतिगृह्याततोऽस्त्राणि प्रहुष्टवदनः शुचिः गच्छन्नेव च काकुस्थो विश्वामित्रम् अथाब्रवीत्। गृहीतास्त्रोऽस्मि भगवन् दुराधर्षः सुरैरपि अस्त्राणां त्वहमिच्छामि संहारान् मुनिपुङ्गव। एवं ब्रुवति काकुस्थे विश्वामित्रो महातपाः संहारान् व्याजहाराथ द्रुतिमान् सुव्रतः शुचिः। सत्यवन्तं सत्यकीर्तिं दृष्टं रभसमेव च प्रतिहारतरं नाम पराङ्मुखम् अवाङ्मुखं लक्ष्यालक्ष्या विमौ चैव दृढनाभासुनाभकौ दशाक्षत तवक्त्रौ च दशशीर्ष शतोदरौ पद्मनाभमहानाभौ दुन्धुनाभस्वनाभकौ ज्योतिषं शकुनं चैव नैरास्य विमलाबुभौ यौगन्धरविनिद्रौ च दैत्यप्रमथनौ तथा शुचिबाहुर्महाबाहुर्निष्कलिर्विरुचस्तथा सार्चिमाली धृतिर्माली वृत्तिमान् रुचिरस्तथा पित्र्यः सौमनश्चैव विधूथम् अकराबुभौ परवीरं रतिं चैव धनधान्यौ च राघव। कामरूपं कामरुचिं मोहमावरणं तथा जृम्भकं सर्पनाथं च पन्थाना वरुणौ तथा कृशाश्वतनयान् राम भास्वरान् कामरूपिणः प्रतीच्छ मम भद्रं ते पात्रभूतोऽसि राघव। बाढमित्येव काकुत्स्थः प्रहुष्टेनान्तरात्मना दिव्यभास्वरदेहाश्च मूर्तिमन्तः सुखप्रदाः। केचिदङ्गारसदृशाः केचित् धूमोपमास्तथा चन्द्रार्कसदृशाः केचित् प्रह्वाञ्जलि पुटास्तथा। रामं प्राञ्जलयो भूत्वा अब्रुवन् मधुरभाषिणः इमे स्म नरशार्दूल शाधि किं करवाम च।
ते गम्यतामिति तानाः यथेष्टं रघुनन्दनः मानसाः कार्यकालेषु साहाव्यं मे करिष्यथ। अथ ते राममामन्त्र्य कृत्वा चापि प्रदिक्षिणम् एवमस्त्विति काकुत्स्थम् उक्त्वा जग्मुर्यथागतम्। स च तान् राघवो ज्ञात्वा विश्वामित्रं महामुनिं गच्छन्नेवाथ मधुरं श्लक्ष्णं वचनमब्रवीत्। किमेतं मेघसङ्काशं पर्वतस्य विदूरतः वृक्षखण्डमितो भाति परं कौतूहलं हि मे। दर्शनीयं मृगाकीर्णं मनोहरमतीव च नाना प्रकारैः शकुनैर्वल्गुभाषैरलङ्कृतम्। निःसृताः स्मो मुनिश्रेष्ठ कान्ताराद्रो महर्षणात् अनया त्वगच्छामि देशस्य सुखवत्तया। सर्वं मे शंस भगवन् कस्याश्रमपदं त्विदं सम्प्राप्ता यत्र ते पापा ब्रह्मज्ञा दुष्टचारिणः। तव यज्ञस्य विघ्नाय दुरात्मानो महामुने भगवन्तस्य ओदेशः सायत्र तव याज्ञिकी। रक्षितव्या क्रिया ब्रह्मन् मया वध्याश्च राक्षसाः एतत्सर्वं मुनिश्रेष्ठ श्रोतुमिच्छाम्यहं प्रभो। हरिः ओम्। श्रीगुरुभ्यो नमः। हरिः ओम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे अष्टाविंशः सर्गः सम्पूर्णम्।